हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। वयं श्रीमातुः शक्तयः इति विषयं पठन्तः स्मः। मूलं तु श्री अरविन्दस्य आङ्ग्लपुस्तकं दि मदर् इत्यस्य संस्कृत अनुवादं वयं परिशीलयन्तः स्मः। महासरस्वती, महेश्वरी, महाकाली, महालक्ष्मी, महासरस्वती इति शक्तीनां विषये पूर्वम् उल्लेखः आसीत्। महासरस्वत्याः विषये इदानीं वयं ज्ञातुं प्रयत्नं कुर्मः। महासरस्वती श्रीमातुः कार्यशक्तिः, सिद्धेः सुव्यवस्थायाः च संसाधिका, तस्याः आत्मसत्ता। एषा चतस्रुषु कनिष्ठा, सा कर्मनिष्पादने निपुणतमा, स्थूलप्रकृतेः समीपतमा च। महेश्वरी विश्वशक्तीनां कार्यस्य विशालरूपुरेखाः निर्धारयति। महाकाली तस्यां बलं प्रवेगं च प्रचोदयति। महालक्ष्मीः तु तासां लयतालान् परिमितिं च आविष्करोति। किन्तु महासरस्वती तासां संविधानस्य कार्यनिष्पादनस्य च प्रत्येकं सूक्ष्म विवरणं अंगानां परस्पर संबंधं, शक्तीनां फलसाधक संयोजनं, परिणामस्य संपूर्ण साफल्यस्य च अमोघया तस्य यथार्थ्यम् एतत् सर्वम् अपि अधितिष्ठति। सकलवस्तूनां विद्या, कला, क्रियाकौशलं च महासरस्वत्याः साम्राज्यम्। सिद्धकर्मिणः अन्तरङ्गं यथायथं च ज्ञानं, सूक्ष्मबोधः, धैर्यं च सम्बोधितमनसः, सचेतनहस्तस्य विवेकशीलदृष्टेः च अत्र निष्प्रमादता। इदं सकलम् अपि सा स्वप्रकृतौ सदा एव सन्धास्यति। तेभ्यः दातुं च पारयति यान् सा वृतवती। इमे शक्तिः वृतवती, इयं शक्तिः समस्त जगतां समर्था, अक्लान्ता, दोषः न भवति इति निर्दिष्टा, सावहिता, सुनिपुणा, निर्मात्री, संविधात्री, प्रशासित्री, कर्म तंत्रवेत्री, दिव्य शिल्पिनी, विभागकर्त्री च। एवं सर्वाः शक्तयः अत्र उच्यन्ते। इतः अत्र अस्माकं स्पष्टता निमित्तम् अत्र विवरणम् अधिकम् अत्र वयं पश्यन्तः स्मः। यदा सा प्रकृतेः रूपान्तरसाधने नवनिर्माणे च प्रवर्तते, तदा तस्याः कार्यप्रयासपूर्णं सुसूक्ष्मं च भवति। तत् अस्माकम् आधारचित्तस्य मन्दम् अन्तर्हीनं च प्रतिभाति प्रायशः। किन्तु वस्तुतः तत् स्थिर प्रसक्तं
సర్వాంగపూర్ణం సకలదోషరహితం చ యతో హి తదీయ కర్మగత సంకల్పః సూక్ష్మ వివేకి అతంద్రితః అశ్రాంతశ్చ ఏతన్నిమిత్తం తత్ర తస్యాః శక్తిः కథం కార్యం కరోతి ఇత్యపి అత్ర సూచయతి. సా శక్తిः అస్మాసు సన్నతా సా ఏకైకం స్వల్పం అపి సూక్ష్మాంశం పశ్యతి అభిమృశతి చ. ప్రత్యేకం సూక్ష్మం దోషం ఛిద్రం చ సూక్ష్మాం కుటిలతాం అపూర్ణతాం వా అన్వేషయతి యత్ కృతచరం యత్ చ అద్యాపి కర్తవ్యతయా అవశిష్టం తసర్వమపి యథాయథం విచారయతి తోలయతి చ. తత్ర తేషాం సమానతామపి పశ్యతి. నాస్తి కిమపి సులఘు ఆపాతతుచ్చం వా యత్ తస్యాః అవధానస్య అయోగ్యం. న కిమపి కామం స్పర్శాతీతం ప్రచ్ఛన్న ఆవేశం అథవా ప్రచ్ఛన్నవేశం వా అంతర్లీనం వా సత్ అపి తదీయ దృష్టిం అతిక్రమితుం అలం. ప్రత్యేకం అపి అంగం పునః పునః సంచకే నిక్షిప్య రూపం రచయమానా సా తావత్ ప్రయస్యతి యావత్ తత్ స్వ సత్యస్వరూపం న ప్రాప్నుయాత్. స్వ యథార్థస్థానే సుప్రతిష్ఠితం న స్యాత్. స్వకీయ సునిశ్చిత ప్రయోజనం చ న పూరయేత్. एतदेव आङ्ग्लभाषां पर्फेक्षन् इति वदन्ति खलु, तदेव अत्र महासरस्वती इति. वस्तूनां सतत साध्यवसाय व्यवस्था पुनर्व्यवस्था सम्पादने तस्याः दृष्टिः सर्वेषु अपि प्रयोजनेषु तेषां पूर्ति साधनेषु च समम् एव पतति. तस्याः अंतर्बोधिः वा अत्र वर्ज्यं वा जानाति. अत्र योग्यकरणं योग्यकालं योग्य अवस्थां योग्य प्रक्रियां च सफलतया निर्धारयति. योग्यता इत्युक्ते यत् आवश्यकं तत् भवेत् इति. अनवधानम् अवहेलनम् आलस्यं प्रति सा गुणापूर्णा. एतत् सा न इच्छति. अन्यमनस्कं सरभसम् अव्यवस्थितं च आचरितं सर्वमपि कर्म सर्वापि ग्राम्यता न्यूनाधिकता लक्ष्यभ्रष्टता तत् सर्वमपि तेषां निर्वहणं तत्करणानां शक्तीनां च निखिलम् अपि मिथ्या अनुयोजनं दुरुपयोगः च अकृत्वा अर्धम् एव कृत्वा वा कार्याणां परित्यागः एतत् सकलमपि तस्याः स्वभावस्य अप्रीतिकरं परकीयं च. सा सर्वदा अर्ध इत्युक्ते अर्धकार्यं कृतमिति सा न इच्छति. यदा तस्याः कार्यं समाप्तं भवति तदा तस्मिन् किमपि विस्मृतं न अवलोक्यते. कोऽपि अंशः अस्थानन्यस्तः परिहृतः सदोषस्थितौ परित्यक्तः वा न प्रतीयते. सर्वमपि सुदृढं निर्दोषं
సంపూర్ణం స్థూల్యం చ ఆభాతి. తత్ర ఇతోపి పూర్ణతాయాः న్యూనం కిమపి తస్యాः తృప్తిం న జనయతి. స్వసృష్టేః సర్వాంగపూర్ణతార్థం అనంతకాలపర్యంతం శ్రమः ఆవశ్యకः చేత్ తం అపి సోఢుం సా ప్రస్తుతా. అతః సర్వాసు అపి శ్రీమాతుః శక్తిషు సా ఏవ మానవం ప్రతి తస్య త్రుటి సహస్రం ప్రతి సర్వాధికం సుచిరం చ సహిష్ణుతాపరాయణా సదయా సస్మితా సన్నిహితా సదా సహాయ స న జ్ఞాయతే విముఖా నిరుత్సాహా వా అనాయాసం సత్యపి పునః పునః వైఫల్యే స దృఢ ఆగ్రహ పరా. तर्हि अस्माभिः अत्र चिन्तनीयं यदि वैफल्यं कुत्रापि भवति चेत् तत्र कार्ये तत्र परिपूर्णता समग्रता नास्ति इति. तदीयहस्तः अस्मभ्यं पदे पदे अवलम्ब्यं ददाति यदि वयम् अनन्यसङ्कल्पाः सरलाः निश्चलाः सत्यहृदयाः च. यतोहि द्वैधचित्तं तस्याः न सह्यं. तस्याः मर्मभेदी व्यङ्ग्यहासः मिथ्याभिनयं वा तत्र पाखण्डम् आत्मवञ्चनं मिथ्याचारं च प्रति अतिनिष्ठुरः. अस्माकम् आवश्यकतापूरणे सा माता संकटेषु सुहृद्भूता निरलसा प्रशांता च सचिवा मार्गदर्शिका च. स्वीया समुज्ज्वल स्मितेन सा विषादस्य चित्त विक्षोभस्य अवसादस्य च मेधान् निरस्यति. मम साहाय्यं सततं सन्निहितम् इति अस्मान् सर्वदा स्मारयति. सनातन सूर्यलोकं प्रति तत्र संकेतयति च. सा अस्मभ्यं सुदृढं शान्तं साभिनिवेशं च तां सन्तत सुगभीर प्रेरणां ददाति. या अस्मान् पराप्रकृतेः सर्वांगपूर्णतां प्रति प्रचोदयति. अन्यासां सर्वासामपि शक्तीनां सकलं कार्यं स्वसम्पूर्णतार्थं तामेव अवलम्बते. यतोहि सा भौतिकाधारं सुदृढं करोति. अंगप्रत्यंगानाम् उपादानं सुनिष्पादयति. सत्तायाः सम्पूर्णम् अपि भवनं विनिर्माय तत् वर्मावृतम् इव सुदृढं करोति. यद्यपि सरस्वती इति अस्माकं विद्याविषये माता इति वयं जानीमः, किन्तु कार्यविषये सा कुत्र अस्ति, अस्माकं कार्येषु तस्याः अनुग्रहः कुत्र अपेक्षते इति वयम् अनेन ज्ञातवन्तः, अवगच्छामः, अनुसरामः.